अथ रुद्रयामळयोक्त श्रीशिवसहस्रनामस्तोत्रम् रुद्राक्षमालाभरणो रुद्राक्षप्रियवत्सलः रुद्राक्षवक्षा रुद्राक्षरूपो रुद्राक्षपक्षकः विश्वेश्वरो वीरभद्रः सम्राट् दक्षमखान्तकः विघ्नेश्वरो विघ्नकर्ता गुरुर्देवशिखामणिः भुजगेन्द्रलसत्कण्ठो भुजङ्गाभरणप्रियः भुजङ्गविलसत्कर्णो भुजङ्गवलयावृतः मुनिवन्द्यो मुनिश्रेष्ठो मुनिवृन्दनिषेवितः मुनिहृत्पुण्डरीकस्थो मुनिः सङ्घैकजीवनः मुनिमृग्यो वेदमृग्यो मृगहस्तो मृगेश्वरः मृगेन्द्रचर्मव्यसनो नारसिंहनिपातनः मृत्युञ्जयो मृत्युमृत्युरपमृत्युविनाशकः दुष्टमृत्युरदुष्टेष्टो मृत्युहा मृत्युपूजितः ऊर्ध्वो हिरण्यः परमो निधनेशोधनाधिपः यज्ञमूर्तिः साममूर्तिर्ऋङ्मूर्तिर्मूर्तिवर्जितः व्यक्तो व्यक्ततमो व्यक्तो व्यक्ताव्यक्ततमोजवी लिङ्गमूर्तिरलिङ्गात्मा लिङ्गालिङ्गात्मविग्रहः ग्रहग्रहो ग्रहाधारो ग्रहाकारो ग्रहेश्वरः ग्रहकृद्ग्रहहृद्ग्राही ग्राहग्राहविलक्षणः कल्पाकारः कल्पकर्ता कल्पलक्षणतत्परः कल्पः कल्पाकृतिः कल्पनाशकः कल्पकल्पकः परमात्मा प्रधानात्मा प्रधानपुरुषः शिवः वेद्यो वैद्यो वेदवेद्यो वेदवेदान्तसंस्तुतः वेदवक्त्रो वेदजिह्वो विजिह्वो जिह्वनाशकः कल्याणरूपः कल्याणः कल्याणगुणसंश्रयः भक्तकल्याणदो भक्तकामधेनुः सुराधिपः पवनः पावको वामो महाकालो मदापहः घोरपातकदावाग्निर्दवभस्मगणप्रियः अनन्तसोमसूर्याग्निमण्डलप्रतिमप्रभः जगदेकप्रभुस्वामी जगद्वन्द्यो जगन्मयः जगदानन्ददो जन्मजरामरणवर्जितः खड्वाङ्गनीतिमान् सत्यो देवतात्मात्मसम्भवः कपालमालाभरणः कपाली विष्णुवल्लभः कमलासनकालाग्निः कमलासनपूजितः कालाधीशस्त्रिकालज्ञो दुष्टावग्रहकारकः नाट्यकर्ता नटवरो महानाट्यविशारदः विराड्रूपधरो धीरो विराड्वृषभवाहनः वृषाङ्गो वृषभाधीशो वृषात्मा वृषभध्वजः महोन्नतो महाकायो महाभक्षो महाभुजः महास्कन्धो महाग्रीवो महावक्त्रो महाशिराः महाहनुर्महादंष्ट्रो महौष्ठश्च महोदयः सुन्दरभ्रूः सुनयनः सुललाटः सुकन्धरः सत्यवाक्यो धर्मवेत्ता सत्यज्ञः सत्यवित्तमः धर्मवान् धर्मनिपुणो धर्माधर्मप्रवर्तकः